श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डं त्रिचत्वारिंशः सर्गः। चित्रमृगदर्शनेन प्राप्तोत्कण्ठा सीता रामलक्ष्मणा आहूय तं दर्शयति। क्वचिदपि चित्रमृगस्वभावदसौ न मृगः, किन्तु मारीचमायेयम् इति लक्ष्मण आक्षिपति। सीताक्षेपं निवार्य तद्ग्रहणे तौ प्रैरयति। निश्चितमायिकत्वोऽपि रामोऽगस्त्येन वातापिरिवायं मेवश्यं वध्योत एनं निहत्याजिनमानीष्य इति प्रतिज्ञाय सीतारक्षणे लक्ष्मणं नियोजयति। सा तं सम्प्रेक्ष्य शुश्रोणी कुसुमानि विचिन्वति। हेमराजतवर्णाभ्यां पार्श्वाभ्यामुपशोभितं प्रहृष्टा चानवद्याङ्गी मृष्टहाटकवर्णिनी भर्तारमपि चक्रन्द लक्ष्मणं चैव सायुधम्। आहूयाहूय च पुनस्तं मृगं साधु वीक्षते। आगच्छ आगच्छ शीघ्रं वै आर्यपुत्र महानुज। दावाहूतौ नरव्याघ्रौ वैदेह्या रामलक्ष्मणौ वीक्षमानौ तु तं देशं तदा ददृशतुर्मृगं। शङ्कमानस्तु तं दृष्ट्वा लक्ष्मणो वाक्यमब्रवीत् तमेवैनमहं मन्ये मारीचं राक्षसमृगं चरन्तो मृगयां हृष्टाः पापेनोपाधिना वने। अनेन निहता राम राजानः कामरूपिणा। अस्य मायाविदो माया मृगरूपमिदं कृतं भानुमत्पुरुषव्याघ्र गन्धर्वपुरसन्निभम्। मृगो हेवं विधो रत्न विचित्रो नास्ति राघव जगत्यां जगति नाथ। मायैशाहिन संशयः एवं ब्रुवाणां काकुस्थं प्रतिवार्य शुचिस्मिता उवाच सीता संहृष्टा छद्मनाहृतचेतना। आर्यपुत्राभिरामोऽसौ मृगो हरति मे मनः। आनयैनं महाबाहो क्रीडार्थं नो भविष्यति। इहाश्रमपदेऽस्माकं बहवः पुण्यदर्शनः। मृगाश्चरन्ति सहिताश्च चमरास्थताम्। वृक्षाः पृषतसङ्घाश्च वानराः किन्नरास्तथा। विहरन्ति महाबाहो रूपश्रेष्ठा महाबलाः। न चान्यः सदृशो राजन् दृष्टः पूर्वं मृगो मया तेजसा क्षमया दीप्त्या यथायं मृगसत्तमः। नानावर्णविचित्राङ्गो रत्नभूतो ममाग्रतः। द्योतयन्वनमव्यग्रं द्योतते शशिसन्निभः। अहो रूपमहो लक्ष्मीः स्वरसम्पश्च शोभना। मृगोद्भुतो विचित्राङ्गो हृदयं हरतीव मे। यदि प्रहरणमभ्येति जीवन्नेव मृगस्थव आश्चर्यभूतं भवति विस्मयं जनयिष्यति। समाप्तवनवासानां राज्यस्थानां च नः पुनः अन्तःपुरे विभूषार्थो मृग एष भविष्यति। भरतस्यार्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगरूपमिदं दिव्यं विस्मयं जनयिष्यति। जीवन्न यदि ते भ्येति ग्रहणं मृगसत्तमः। अजिनं नरशार्दूल रुचिरं तु भविष्यति। निहतस्यास्य सत्त्वस्य जाम्बूनदमव्यचि शस्यभृस्यां विनीतायामिच्छाम्यहमुपासितुम्।
कामवृत्तामिदं रौद्रं स्त्रीणामसदृशं मतं वपुषा त्वस्य सत्त्वस्य विस्मयो जनितो मम तेन काञ्चन रोम्ना तु मणिप्रवरणशृङ्गिणा तरुणादित्यवर्णेन नक्षत्र पतवर्चसा बभूव राघवस्यापि मनोविस्मयमागतम् इति सीतावच श्रुत्वा दृष्ट्वा च मृगमद्भुतं लोभितस्तेन रूपेण सीतया च प्रचोदितः उवाच राघवो हृष्टो भ्रातरं लक्ष्मणं वचः पश्य लक्ष्मण वैदेह्या स्पृहामुल्लसितामिमाम् रूपश्रेष्ठतया हेष मृगोद्यन भविष्यति नवने नन्दनोद्येशेन चैत्ररथ संश्रये कुतः पृथिव्यां सौमिद्रे योऽस्य कश्चित् समो मृगः प्रतिलोमानुलोमाश रुचिरारोमराजयः शोभन्ते मृगमाश्रित्य चित्राः कनकबिन्दुभिः पश्यास्य जृम्बमानास्य दीतामग्निशिकोपमां जिह्वां मुखान्निस्सरन्ति मेघादिव शतह्रदां मसारगल्वर् कुमुकः शङ्खमुक्तानि बोधरः कस्य नामानि रूप्योऽसौ न मनो लोभये मृगः कस्य रूपमिदं दृष्ट्वा जाम्बूदनमयप्रभं नानारत्नमयं दिव्यं न मनो विस्मयं व्रजेत् मांसहेतोप्रपि मृगान् विहारार्थं च दन्विनः घ्नन्ति लक्ष्मणराजानो मृगयायां महावने धनानि व्यवसायेन विचार्यन्ते महावने धातवो विविधाश्चापि मणिरत्नसुवर्णिनः तत्सारमखिलं नृणां धनं विचर्य वर्धनं मनसा चिन्तितं सर्वं यथा शुक्रस्य लक्ष्मण अर्थीयेनार्थकृत्येन संव्रजत्य विचारयन् तमर्थमते शास्त्रज्ञा प्राहुरर्त्या सुलक्ष्मण एतस्य मृगरत्नस्य परार्ध्ये काञ्चन त्वचि उपवेक्ष्यति वैदेही मया सह सुमध्यम न कादली न प्रियकी न प्रवेणी न चाविकी भवेदेतस्य सदृशी सपर्शेनेति मे मतिः एष चैव मृगश्रीमान् यश्च दिव्यो नभश्चरः उभावेतौ मृगौ दिव्यौ तारा मृगमही मृगौ यदि वायं तथा यन्मा भवेत् वदसि लक्ष्मण मायेषा राक्षसस्येति कर्तव्योऽस्य वदो मया एतेन हि नृशंसेन मारीचेना कृतात्मना वने विचरता पूर्वं हिंसिता मुनिपुङ्गवाः उत्थाय बहवो येन मृगयायां जनाधिपाः निहता परमेश्वासस्तस्माद्वद्यस्त्वयं मृगः पुरस्तादिह वाताभिः परिभूय तपस्विनः उदरस्थो द्विजानन्ति स्वगर्भो अश्वतरीमिव सकदाचिश्च चिराल्लोके आससाद महामुनिम् अगस्त्यं तेजसा युक्तं भक्ष्यस्तस्य बभूवः समुत्थाने च तद्रूपं कर्तुकामं समीक्ष्यतम् उत्स्यमयित्वा तु भगवान् वातापि मिदमब्रवीत् त्वया विगणय्य पदा त्वया विगण्य वातापे
परिभूताश्च तेजसा जीवलोके द्विजश्रेष्ठास्तस्मादसि जरां गतः तद्रक्षो न भवेदेव वातापिरिव लक्ष्मण मद्विदं योति मन्येत धर्मनित्यं जितेन्द्रियम् भवेद्धतोऽयं वातापीर अगस्त्येनेव मागतः इह त्वं भव सन्नद्धो यन्त्रितो रक्ष मैथिलीम् अस्यामायत्तमास्माकं यत्कृत्यं रघुनन्दन अहमेव अहमेनं वदिष्यामि ग्रहीष्याभ्य यथवा मृगं यावद्गच्छति यावद्गच्छामि सौमित्रे मृगमानायितुं द्रुतं पश्य लक्ष्मण वैदेह्या मृगत्वचि गतां स्पृहां त्वचा प्रधानया हेष मृगोद्यन भविष्यति अप्रमत्तेन तेष शव्यम् अशव्य आश्रमस्थेन सीतया यावत् पृषतमेकेन सायकेन निहन्यहम् हत्वै तच्छर्म आदाय शीघ्रमेष्यामि लक्ष्मण प्रदक्षिणेनातिबलेन पक्षिणा जटायुषा बुद्धिमता च लक्ष्मण भवा प्रमत्त प्रतिगृह्य मैथिलीं प्रतिक्षणं सर्वत एव शङ्कितः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे त्रिचत्वारिंशः सर्गः।